इदानीं वयं समूहे साधना मन्त्रस्य जपं कुर्याम्। अक्षरम् अहं पुरुषोत्तम दासोऽस्मि। अक्षरसदृशः अहं पुरुषोत्तमस्य दासः अस्मि। अक्षरम् अहं पुरुषोत्तम दासोऽस्मि। अक्षरसदृशः अहं पुरुषोत्तमस्य दासः अस्मि। अधुना वयं गद्गदकण्ठेन प्रार्थनां कुर्याम। हे महाराजाः, हे स्वामिनः, हे प्रमुख स्वामी महाराजाः, हे महंत स्वामी महाराजाः, सर्वेभ्य सत्संगस्य यथार्थं सुखं प्राप्येत। तदर्थं सर्वासाम् उपाधीनां निवारणं कुर्वन्तु। अन्तः शत्रुतः अहं ममत्वरूपी मायातः तथा च कुसंगतः रक्षां कुर्वन्तु। भवत्सु तथा भवतां भक्तेषु अखण्डं दिव्यभावः वर्तेत्। सर्वेषां दासः भवेम्। सर्वत्र सर्वकाले गुणानाम् एव दर्शनं भवेत्। ऐक्यं च वर्धयितुं बलं लभ्येत्। अक्षर पुरुषोत्तम सिद्धान्तः अस्माकं जीवेषु दृढो भवेत्। तस्य च प्रवर्तनं क्रियेत्। अस्मिन्नेव जन्मनि एकान्तिक धर्मं सिद्धं कृत्वा अक्षरधाम प्राप्नुयाम्। एवं आशीर्वादान् ददतु। अस्याः प्रार्थनायाः परिपूर्तये तथा च परमपूज्य महंत स्वामी महाराजानां स्वास्थ्यम् अखण्डं निरामयं भूयात्। सकले विश्वे ऐक्यं शान्तिश्च प्रवर्तयाताम्। सर्वे तनु मनोधनैः सर्वप्रकारेण सुखिनः भवेयुः। सर्वेषां च शुभसङ्कल्पाः सिद्धा भवेयुः। तदर्थम् इदानीं वयं स्वामीनारायण महामन्त्रस्य जापेन प्रार्थनां करिष्यामः।